नासाग्रं पीनगण्डं परबलमथनं बद्धकेयूरहारम् रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशाधार्धबाहुम् वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः केके नृसिंहाष्टके नरवरसदृशं देवभीत्वं गृहीत्वा देवन्द्यो विप्रदण्डं प्रतिवचनभयायाम्यनप्रत्यनैषीः शापञ्चापञ्चखड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्येदैत्यनादं प्रकचविविदुषा पातु मां नारसिंहः झं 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 झकारं झष झष झषितं जानुदेशं झकारम् हुं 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 हकारं हरितकः हसायन्ति शेवं वकारम् वं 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 वकारं वदनदलितदं वामपक्षं सुपक्षम् लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः भूतप्रेतपिशाचयक्षगणशो देशान्तरोच्चाटनाम् चोरव्याधिमहज्वरं भयहरं शत्रुक्षयं निश्चयम् सन्ध्याकाले जपतमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरो वरस्तु जयिता सत्पूजितां भूतये इति श्री विजयेन्द्रतीर्थकृतं श्रीषोडशबाहुनृसिंहाष्टकं सम्पूर्णम्। ॐ वज्रनखाय विद्महे तीक्ष्णदंष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। ॐ